प्रभु आप हमारे साथ हो ये हमें विश्वास है लघु शांति स्तबन सूत्र शांतिम शांति निशांतम शांतम शांता शिवम नमस्कृत्य स्तोतु शांति निमित्त मंत्र पद शांत स्तौमी निश्चित वचसे नमो नमो भगवते रते पूजाम शान्तिजिनाय जयवते यशस्विने स्वामिने दमीनां सकलातिशेषकुमः सम्पत्तिसमन्विताय शस्याय त्रैलोक्यपूजिताय च नमो नमः शान्तिदेवाय स्वामिक संपुजिताय न जिताय तमाय सततं नमस्तस्मै सर्वुरीतौनाश न कराय सर्वा शिव प्रशमानुष्ट ग्रह भूत शाकि प्रमथनाय नाम मंत्र प्रधानवाक्योपयोगा विजया कुरुते जनहित नमततम नमत भवतु नमस्ते भगवती विजय सुजय पर अपराजिते जगत्यां जयतिति जयावहे भवति सर्वस्यापि च सङ्गस्य प्रददे साधूनां च सदा शिव सुतुष्टि पुष्टिप्रदे जियाः भव्यानां कृतसिद्धे निर्वृति निर्वाणजननि सत्त्वानाम् अभयप्रदाननिरते नमोऽस्तु स्वस्ति प्रदे तुभ्यम् भक्तानाम जंतुनाम शुभावहे शुभा नित्य मुद्दते देवी सम्यक दृष्टि नाम धृति रति मति बुद्धि प्रदानाय जिनशासन शासन निरता नाम शांति नाम च जगति जनता नाम श्री संपत कीर्ति यशो जय देवी विजय स्व सलिला नल विश धर, दुष्ट ग्रह राज रोग रण भयतः राक्षस्रीपुगणमारी चौरेति दिव्यः अथ रक्ष रक्ष शुशिवं कुरुकुरु शान्तिं च कुरुकुरु सदेति तुष्टिं कुरुकुरु पुष्टिं कुरुकुरु स्वस्तिं च कुरुकुरु त्वं भगवति गुणवती शिवशान्ति तुष्टि पुष्टि स्वस्तिः कुरु कुरु जनानाम् ओम् इति नमो नमो रां ह्रीं रुं रः यः क्षः दिं फट् फट् स्वाहा एवमाक्षर पुरस्सरं संस्तुता जया देवी कुरुते शान्तिं नमतां नमो नमः शान्तये तस्मै इति पूर्वसूरि दर्शित मन्त्रपदविदर्भितः स्तवः शान्तेः सलिलादि भयविनाशी शान्त्यधिकरश्च भक्तिं ताम् यश्चैन्नम् पठति सदा श्रुणोति भावयति वा यथायोगम् स हि शान्तिपदं न्यायात् सूरिः श्रीमान् देवश्च उपसर्गा यान्ति छिद्यन्ते विघ्नवलयः मनः प्रसन्नतामेति पूज्यमाने जिनेश्वरे सर्वमङ्गलमाङ्गल्यं सर्वकल्याणकारणं प्रधानं सर्वधर्माणां जैनं जयति शासनं जय जिनेन्द्र